अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपे भक्ति संयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्या ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्या धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि आ
सिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपे भक्ति संयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुया विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठ सिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द
एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योज प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते गुहो द्वादश एव च त्रयोदश
दशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीय अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुय विद्या
लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते Thank you.
अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं सिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेत् भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुया विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठ सिद्ध्यर्थे जपे विनियोगः आ
శిఖివాహనం త్రినయనం చిత్రాంబరాలంకృతం శక్తిం వజ్రమసిం త్రిశూలమభయం ఖేటం ధనుశ్చక్రకం పాశం కుక్కుటమంకుశం చ వరదం హస్తైర్దధానం సదా ధ్యాయే దీప్సిత సిద్ధిదం శివసుతం స్కందం సురారాధితం ప్రథమో జ్ఞాన శక్త్యాత్మా ద్వితీయ స్కంద ఏవ చ అగ్ని గర్భ స్మృతి శరవణోద్భవః సప్తమః కార్తికేయశ్చ కుమారశ్చాష్టమస్తథా నవమః షణ్ముఖః ప్రోక్తః తారకారిః స్మృతో దశ ఏకాదశశ్చ సేనానిః గుహో ద్వాదశ ఏవ చ త్రయోదశో బ్రహ్మచారీ శివతేజశ్చతుర్దశ క్రౌంచధారీ పంచదశ షోడశ శిఖివాహనః షోడశైతాని నామాని యోజపేత్ భక్తి సంయుతః బృహస్పతి సమో బుద్ధ్వా తేజసా ప్రార్థయతే మత్యః తత్సర్వం లభతే ధ్రువం యద్యత్ ప్రార్థయతే మత్యః తత్సర్వం లభతే ధ్రువం తత్సర్వం లభతే ధ్రువం తత్సర్వం లభతే ధ్రువం అస్య శ్రీ సుబ్రహ్మణ్య షోడశ నామ స్తోత్ర మహామంత్రస్య అగస్త్యో భగవాన్ ఋషిః అనుష్టుప్ ఛందః సుబ్రహ్మణ్యో దేవతా మమేష్ట శిఖివాహనం త్రినయనం చిత్రాంబరాలంకృతం శక్తిం వజ్రమసిం త్రిశూలమభయం ఖేటం ధనుశ్చక్రకం పాశం కుక్కుటమంకుశం చ వరదం హస్తైర్దధానం సదా ధ్యాయే దీప్సిత సిద్ధిదం శివసుతం స్కందం సురారాధితం ప్రథమో జ్ఞాన శక్త్యాత్మా ద్వితీయ స్కంద
स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्ति संयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवम् अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः स्कन्द एव च अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा
प्रश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवम् यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं